ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद अमोद सुरानन्दो मदोत्कटः हेरम्ब शम्बर शम्भुः लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादकः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धिसिद्धिविनायकः अविघ्नस्तुम्बुरः सिंहवाहनो मोहिनीप्रिया कटङ्गको राजपुत्रः शाकलः सम्मितोमितः कूष्माण्डसामसम्भूति दुर्जयो धूर्जयो जयाः भूपतिर्भुवनानां च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियः प्रतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेलीकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमा